व्यङ्कटेस्तोत्रसंस्कृतमधु व्यङ्कटेशो वासुदेवा प्रद्युम्नवमितविक्रमः सङ्कर्षणोऽनिरुद्धश्च शेषाद्वीपतिरेवचः जनार्दनः पद्मनामो वेङ्कटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपतिः कृष्णाकेशवो गरुडध्वजः वराहो वामनश्चैव नारायण अधोक्षजः श्रीधरः पुण्डरीकाक्षः सर्वदेवस्तुतो हरिः श्रीनृसिंहो सूत्रकारः पुरातनः रमानाथो महाभर्ता मधुरः पुरुषोत्तमः चोलपुत्रप्रिया शान्तो ब्रह्मादिना वरप्रदः श्रीनिधि सर्वभूतानां भयकृदभयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावासः श्रीनिवासः श्रियः पतिः अच्युतानन्दगोविन्दविष्णुर्वेङ्कटनायकः सर्वदैवैकशरणं सर्वदैवेकदेवतं समस्तदेवकवचं सर्वदेवशिखामणिः इतिदं कीर्तितं यस्य विष्णोर्मिततेजसः त्रिकाले यः पठे नित्यं पापं तस्य न विद्यते राजद्वारे पठेद घोरे सङ्ग्रामे रिपुसङ्कटे भूतसर्पपिशाचादिभयं नास्ति कदाचनम् अपुत्रो लभते पुत्रान् निर्धनो धनवान् भवेत् मुच्यते रोगात् बद्धो मुच्यते बन्धनात् यद्यदिष्टतं लोके तत्तत् प्राप्नोत्यसंशयः ऐश्वर्यं राजसन्मानं भुक्तिमुक्तिफलप्रदम् विष्णुर्लोकेकसोपानं सर्वदुःखैकनाशनं सर्वैश्वर्यप्रदं नृणान् सर्वमङ्गलकारकं मायाभिपरमानन्दं त्यक्त्वा पुष्करिणी तिरे रमया सह मोदते कल्याणाद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः वेङ्कटेशो वासुदेवा प्रद्युम्नौमितविक्रमः अनिरुद्धश्च शेषाद्रिपतिरेव जनार्दनः पद्मनामो वेङ्कटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपतिः कृष्णाकेशवो गरुडध्वजः वराहो वामनश्चैव नारायण अधोक्षजः श्रीधरः पुण्डरीकाक्षः सर्वदेवस्तुतो हरिः श्रीनरसिंहो महासिंहा सूत्रकारः पुरातनः रमानाथो महाभर्ता मधुरः पुरुषोत्तमः चोलपुत्रप्रिया शान्तो ब्रह्मादिना वरप्रदः श्रीनिधि सर्वभूतानां भयकृदभयनाशनः श्रीरामो रामभद्रश्च भवबन्धेकमोचकः भूतावासो गिरावासः श्रीनिवास श्रियः पतिः अच्युतानन्दगोविन्द विष्णुर्वेङ्कटनायकः सर्वदैवैकशरणं सर्वदैवैकदेवतं समस्तदेवकवचं सर्वदेवशिखामणिः इतिदं कीर्तितं यस्य विष्णोर्मिततेजसः त्रिकाले यः पठे नित्यं पापं तस्य न विद्यते राजद्वारे पठेद्घोरे ङ्ग्रामे रिपुसङ्कटे भूतसर्पपिशाचादि भयं नास्ति कदाचनम् अपुत्रो लभते पुत्रान् निर्धनो धनवान न रोगार्ते मुच्यते रोगात् बद्धो मुच्यते बन्धनात् यद्यदिष्टतं लोके तत्तत् प्राप्नोत्यसंशयः ऐश्वर्यं राजसन्मानम् क्तिमुक्तिफलप्रदं विष्णुर्लोके कसोपानं सर्वदुःखे कनाशनं सर्वैश्वर्यप्रदं नृणान् सर्वमङ्गलकारकं मायाविपरमानन्दं त्यक्त्वा वैकुण्ठमुत्तं स्वामिपुष्करिणीतिरे रमया सह मोदते कल्याणाद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः व्यङ्कटेशो वासुदेवा प्रद्युम्नवमितविक्रमः अनिरुद्धश्च शेषाद्रिपतिरेव जनार्दनः पद्मनामो वेङ्कटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपतिः कृष्णः केशवो गरुडध्वजः वराहो वामनश्चैव नारायण अधोक्षजः श्रीधरः पुण्डरीकाक्षः सर्वदेवस्तुतो हरिः महासिंहा सूत्रकारः पुरातनः रमानाथो महाभर्ता मधुरः पुरुषोत्तमः महा, चोलपुत्रप्रिया शान्तो ब्रह्मादिना वरप्रदः श्रीनिधि सर्वभूतानां भयकृदभयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावासः श्रीनिवासा श्रियः पतिः अच्युतानन्दगोविन्दविष्णुर्वेङ्कटनायकः सर्वदैवैकशरणं सर्वदैवैकदेवतं समस्तदेवकवचं सर्वदेवशिखामणिः इतिदं कीर्तितं यस्य विष्णोर्मिततेजसः यः पठे नित्यम् पापं तस्य न विद्यते राजद्वारे पठेद्घोरे सङ्ग्रामे रिपुसङ्कटे भूतसर्पपिशाचादि भयं नास्ति कदाचनम् अपुत्रो लभते पुत्रान् निर्धनो धनवान भवे, रोगार्ते मुच्यते रोगात् बद्धो मुच्यते बन्धनात् लोके तत्तत् प्राप्नोत्य संशयः ऐश्वर्यं राजसन्मानं भुक्तिमुक्तिफलप्रदं विष्णुर्लोकैकसोपानं सर्वदुःखैकनाशनं सर्वैश्वर्यप्रदं नृणान् सर्वमङ्गलकारकं मायाविपरमानन्दं त्यक्त्वा वैकुण्ठमुत्तमम् स्वामि तिरे रमया सह मोदते कल्याणाद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः इति श्री वेङ्कटेश्रोत्र सम्पूर्णम् व्यङ्कटेशो वासुदेवा प्रद्युम्नोमित विक्रमः अनिरुद्धश्च शेषाद्विपतिरेवचः जनार्दनः पद्मनामो वेङ्कटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपतिः कृष्णाकेशवो गरुडध्वजः वराहो वामनश्चैव नारायण अधोक्षजः श्रीधरः पुण्डरीकाक्षः सर्वदेवस्तुतो हरिः श्रीनरसिंहो सूत्रकारः पुरातनः रमानाथो महाभर्ता मधुरः पुरुषोत्तमः चोलपुत्रप्रिया शान्तो ब्रह्मादिनावरप्रदः श्रीनिधिः सर्वभूतानां भयकृदभयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावासः श्रीनिवासः श्रियः अच्युतानन्दगोविन्द अच्युतानन्दगोविन्दविष्णुर्वेङ्कटनायकः सर्वदैवैकशरणं सर्वदैवैकदेवतं समस्तदेवकवचं सर्वदेवशिखामणिः इदम् कीर्तितं यस्य विष्णोर्मिततेजसः त्रिकाले यः पठे नित्यं पापं तस्य न विद्यते राजद्वारे पठेद् घोरे सङ्ग्रामे रिपुसङ्कटे भूतसर्पपिशाचादि भयं नास्ति कदाचनम् अपुत्रो लभते पुत्रान् निर्धनो धनवान् भवेत् मुच्यते रोगात् मुच्यते बन्धनात् यद्यदिष्टतं लोके तत्तत् प्राप्नोत्यसंशयः ऐश्वर्यं राजसन्मानं भुक्तिमुक्तिफलप्रदं विष्णुर्लोके कसोपानं सर्वदुःखैकनाशनम् सर्व ऐश्वर्यप्रदं नृणान् सर्वमङ्गलकारकम् मायाविपरमानन्दं त्यक्त्वा वैकुण्ठमुत्तम् स्वामि तिरे रमया सह मोदते कल्याणाद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः इति श्रीवेङ्कटेशस्त्रोत्रसम्पूर्णं व्यङ्कटेशो वासुदेवा प्रद्युम्नवमितविक्रमः सङ्कर्षणोऽनिरुद्धश्च शेषाद्रिपतिरेव जनार्दनः पद्मनामो वेङ्कटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपतिः कृष्णाकेशवो गरुडध्वजः वराहो वामनश्चैव नारायण अधोक्षजः श्रीधरः पुण्डरीकाक्षः सर्वदेवस्तुतो हरिः श्रीनृसिंहो सूत्रकारः पुरातनः रमानाथो महाभर्ता मधुरः पुरुषोत्तमः चोलपुत्रप्रिया शान्तो ब्रह्मादिना वरप्रदः श्रीनिधि सर्वभूतानां भयकृदभयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावासः पतिः अच्युतानन्दगोविन्द अच्युतानन्दगोविन्दविष्णुर्वेङ्कटनायकः सर्वदैवेकशरणम् सर्वदैवेकदेवतं समस्तदेवकवचं सर्वदेवशिखामणिः इतिदं कीर्तितं यस्य विष्णोर्मिततेजसः त्रिकाले यः पठे नित्यं पापं तस्य न विद्यते राजद्वारे पठेद घोरे सङ्ग्रामे रिपुसङ्कटे भूतसर्पपिशाचादिभयं नास्ति कदाचनम् अपुत्रो लभते पुत्रान् निर्धनो धनवान् भवेत् रोगार्ते मुच्यते रोगात् मुच्यते बन्धनात् यद्यदिष्टतं लोके तत्तत् प्राप्नोत्यसंशयः ऐश्वर्यं राजसन्मानं भुक्तिमुक्तिफलप्रदम् विष्णुर्लोके कसोपानं सर्वदुःखेकनाशनं सर्वैश्वर्यप्रदं नृणान् सर्वमङ्गलकारकं मायाविपरमानन्दं त्यक्त्वा वैकुण्ठमुत्तं स्वामिपुष्करिणीतिरे रमया सह मोदते कल्याणाद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः इति श्रीवेङ्कटेश्रोत्रसम्पूर्णं व्यङ्कटेशो वासुदेवा प्रद्युम्नवमितविक्रमः अनिरुद्धश्च शेषाद्रिपतिरेव च जनार्दनः पद्मनामो वेङ्कटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपतिः कृष्णा केशवो गरुडध्वजः वराहो वामनश्चैव नारायण अधोक्षजः श्रीधरः पुण्डरीकाक्षः सर्वदेवस्तुतो हरिः महासिंहा सूत्रकारः पुरातनः रमानाथो महाभर्ता मधुरः पुरुषोत्तमः महा, चोलपुत्रप्रिया शान्तो ब्रह्मादिना वरप्रदः श्रीनिधि सर्वभूतानां भयकृदभयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावासः श्रीनिवासा श्रियः पतिः अच्युतानन्दगोविन्दविष्णुर्वेङ्कटनायकः सर्वदैवैकशरणं सर्वदैवैकदेवतं समस्तदेवकवचं सर्वदेवशिखामणिः इतीदं कीर्तितं यस्य विष्णोर्मिततेजसः त्रिकाले यः पठे नित्यम् पापं तस्य न विद्यते राजद्वारे घोरे, सङ्ग्रामे रिपुसङ्कटे भूतसर्पपिशाचादि भयं नास्ति कदाचनम् अपुत्रो लभते पुत्रान् निर्धनो धनवान भवे, रोगार्ते मुच्यते रोगात् बद्धो मुच्यते बन्धनात् यद्यदिष्टतं लोके तत्तत् प्राप्नोत्य संशयः ऐश्वर्यं राजसन्मानं भुक्तिमुक्तिफलप्रदं विष्णुर्लोकैकसोपानं सर्वदुःखैकनाशनं सर्वैश्वर्यप्रदं नृणान् सर्वमङ्गलकारकं मायाविपरमानन्दं त्यक्त्वा वैकुण्ठमुत्तम् स्वामी तिरे रमया सह मोदते कल्याणाद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः इति श्रीवेङ्कटेश्रोत्रसम्पूर्णम्